येनाक्षरसमाम्नायमधिगम्यं महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। वयं ह्यः यद् सर्वम् अभवत् फण्डाहृदिममिताभ्यां कौसल्यकर्मार्याभ्यां च अणोद्यचः उदीचां वृद्धातगोत्रादिति पर्यन्तम् अस्माकम् अभवत् इत्युक्ते वयम् अपत्याधिकारप्रकरणस्य सामान्यतः अन्तिम भागे वयं स्मः इदानीं कानिचन सूत्राणि इतोपि सन्ति तर्हि अपत्याधिकारप्रकरणम् अत्र समाप्तं भवति वाकिनादीनां कुक्च इति सूत्रम् वाकिनादीनां कुक्च वाकिनादीनां कुक् च इति त्रिपदं सूत्रम् वाकिनादीनां कुक् च इति त्रिपदं सूत्रम् उदीचां वृद्धाद् अगोत्राद् इति अनुवर्तते फिञ् इति अनुवर्तते फिञ् विधायकं सूत्रम् फिञ् विधायकं वैकल्पिकमस्ति तस्य आपत्यं ज्ञाप्रातिपदिकात् इत्यादिकम् अस्ति तत्र अपत्यार्थे वाकिनादि वाकिन गोत्रप्रत्ययान्त भिन्न इति तत्र वृद्धाद् अगोत्राद् इति अस्ति खलु वृद्धसंज्ञक अनुवृत्ति अस्ति उदीचां वृद्धाद् अगोत्राद् इति तर्हि तस्मात् किं भवति तत्र अगोत्रात् इति गोत्रप्रत्ययान्त भिन्न वृद्धसंज्ञक वाकिनादिगणपठित शब्देभ्यः वाकिनादि वाकिन इत्यादि पठित शब्देभ्यः उदीच्य आचार्याणां मते किं भवति भिन्न प्रत्ययः तथा कुक् आगमः च भवति कुक् आगमः भवति भिन्न प्रत्ययः भवति कुक् आगमः च भवति इत्यर्थः तत्र उदीचाम् इति कृत्वा वैकल्पिकं भवति कारणं तत् केवलं तस्मिन् प्रदेशे अन्यत्र तथा नास्ति तदेव तत्र उदीचां यत्र शेषपूरणेन सूत्रं व्याचष्टे अपत्ये फिञ् वा इति चकाराद् उदीचाम् इति फिञ् इति च अनुवर्तते इति भावः तथा च वाकिनादिभ्यः किं सूत्रं तथा च वाकिनादिभ्यः वाकिनादिगणपठितशब्देभ्यः फिञ् वा स्यात् प्रकृतीनां कुगागमश्चेति फलितं प्रकृतीनां कुक् आगमः च इति फलितं कुगागमः इति कुक् आगमः इति च फलितम् इति अर्थः तर्हि तत्र स्पष्टमस्ति प्रकृतेः कुक् आगमः भवति अनन्तरं फिञ् प्रत्ययः च भवति तर्हि तत्र स्पष्टं तत्र तेन किम् उदाहरणं वाकिनस्य अपत्यं वाक् आद्यन्तौ टकितौ न आद्यन्तौ टकितौ अन्तावयवः भवति कुक् अन्तावयवः भवति ठीक है वाकिनकायनिः इति रूपं वाकिनकायनि इति रूपं वाकिनस्य कथं भवति वाकिनकायनि इति वाकिनकायनि इत्यस्य किं वाकिनकस्य अपत्यं
इति। वाकिन शब्दः तत्र वाकिनस्य अपत्यं वाकिन वाकिन इति आदिवृद्धि अस्ति वृद्धि तत्र आदौ वृद्धिवर्णः अस्ति इति कृत्वा वृद्धसंज्ञकमस्ति गोत्रापत्यत्वं नास्ति तत्र वाकिन वाकिन शब्दात् भिन्न प्रत्ययः वाकिन भिन्न कुक् आगमः च तर्हि वाकिन क वाकिन क फि तस्य स्थाने आयनादेशः आयनि आयनि भवति। सो वायनक वाकन वा वाकिनक क्षम्यतां वाकिनक वाकिनक आयनि वाकिनकायनि वाकिनकायनि इति रूपम्। वाकिन इति कश्चन तस्य अपत्यं तावदेव तत्र वाकिनः कः इति न ज्ञायते। तस्य यदि अपरमस्ति अन्येषाम् आचार्याणां मते तु तत्र उदीच्यदेशे अस्ति वैकल्पिकमस्ति अन्येषाम् आचार्याणां मते तु किं भवति वाकिनि इतर आचार्याणां मते वाकिनि अत इञ् इञ् प्रत्ययः भवति वाकिन इञ् वाकिन इञ् वाकिनि इति भवति इञ् भवति चेत् यस्य इति चेत् अकारलोपः वाकिन इ वाकिनि वाकिनि इति रूपं भवति। यदि एवं वाकिनकादीनां कुक्ष इति अस्ति। अग्रिमं सूत्रं पुत्रान्ताद् अन्यतरस्याम् इति सूत्रम्। पुत्रान्ताद् अन्यतरस्याम् पुत्रान्ताद् अन्यतरस्याम् इति। पुत्रान्ताद् अन्यतरस्याम् इति सूत्रम् अस्माद्वा फिञ् सिद्धः तस्मिन् परे पुत्रान्तस्य वा कुक् विधीयते इति अस्ति। पुत्रान्त शब्दः फिञ् प्रत्ययस्य विधानं भवति वैकल्पिकं विधानं भवति पाक्षिक विधानम् अस्ति। फिञ् प्रत्ययस्य पुत्रात् अन्यतरस्याम् इति पदच्छेदः कुक् इति अनुवर्तते। उतीचां वृद्धात् अगोत्रात् फिञ् एतत् सर्वं तस्यापत्यं तद्धिताः ज्ञाप्रातिपदिकादि। अत्र वस्तुतः किं भवति इत्युक्ते वैकल्पिक विधानमस्ति गार्गीपुत्रिकायणि विकल्पेन कुकागमः अपि अत्र विधीयते। गार्गीपुत्रिकायणि गार्गीपुत्रायणि गार्गीपुत्रिः इति त्रिधा रूपं भवति तत्र पश्यतु सूत्रार्थं पश्यामः। गोत्रप्रत्ययान्त भिन्न वृद्ध संज्ञक इतर वृद्ध संज्ञक अर्थात् आदिवृद्धि यत्र अस्ति तत्र वृद्ध संज्ञक पुत्र शब्दान्त प्रातिपदिकात् तदेव अस्मात् इति किं किमस्ति अस्मात् इत्युक्ते गोत्रप्रत्ययान्त भिन्न वृद्ध संज्ञक पुत्र शब्दान्त प्रातिपदिकात् फिञ् प्रत्ययः परे भवति चेत् केवलं फिञ् प्रत्ययः परे भवति चेत् अन्यत्र न फिञ् प्रत्ययः परे भवति चेत् तदेव
अस्मात् फिञ् सिद्धः तस्मिन् परे फिञ् प्रत्यये परे किं भवति विकल्पेन कुक् आगमः भवति इति विकल्पेन पुत्रान्तशब्दस्य विकल्पेन कुक् भवति कुक् स्यात् नियमाः के निमित्तानि कानि गोत्रप्रत्ययान्त भिन्न वृद्धसंज्ञक पुत्रशब्दान्त प्रातिपदिकम् एतावत् तत्र विषय तस्मात् फिञ् प्रत्यये परे किं भवति फिञ् प्रत्यये परे विकल्पेन कुक् आगमः भवति इत्यर्थः तत्र स्पष्टता अस्ति एवमस्ति तर्हि उदाहरणं तत्र अस्ति गार्गीपुत्रः गार्गीपुत्रस्य अपत्यम् गार्गीपुत्र शब्दात् फिञ् प्रत्ययः तु भवत्येव तर्हि तत्र गार्गीपुत्र फिञ् अनेन सूत्रेण विकल्पेन कुकागमः तर्हि गार्गीपुत्र क गार्गीपुत्र क आयनि फिञ् इत्यस्य स्थाने आयनि गार्गीपुत्रकायनि इति रूपं भवति गार्गीपुत्रकायनि गार्गीपुत्रिकायनि इति मुद्रणदोषः पुस्तके दृश्यते गार्गीपुत्रकायनि इति भवति यदि ममैव एडिशन् भवताम् हस्ते अस्ति चेत् तत्र कश्चन मुद्रणदोषः अस्ति कौमुद्यां गार्गीपुत्रिकायणिः इति मुद्रितमस्ति वस्तुतः गार्गीपुत्रिका इति न भवति गार्गीपुत्रकायणि इति भवति गार्गीपुत्रः इति अस्ति खलु गार्गीपुत्र क आयनि गार्गीपुत्रकायनि नकारस्य णत्वे गार्गीपुत्रकायणि इति रूपं भवति गार्गीपुत्रकायणि इति एकं रूपं भवति वैकल्पिकमस्ति यदि कुक्कागमः न भवति चेत् वैकल्पिकमस्ति तत्र किं भवति गार्गीपुत्रायणि इति भवति गार्गीपुत्र फिञ् गार्गीपुत्र फिञ् तदनन्तरं गार्गीपुत्र आयनि गार्गीपुत्रायनि तदभवत् इदानीं फिञ् अपि नास्ति कुक् अपि नास्ति चेत् गार्गीपुत्री अत इञ् अत इञ् गार्गीपुत्रस्य अपत्यमित्यर्थे अत इञ् तर्हि एवं उदीचां वृद्धातगोत्रात् एकद्वेष त्रिरूपत्रयं भवति एतस्य
हाँ। उतीचां वृद्धादगोत्रादिति सूत्रसङ्ख्यां वदतु एकवारम्। 4 उतीचां बहु 1 पूर्वमस्ति इति मन्ये। कुत्र अस्ति? तस्मात् प्रागेव न श्रूयते। हा, दृष्टम्। अस्तु सूत्रद्वयात् अस्तु अस्तु। दृष्टम्। अस्तु, उतीचां मते चलति खलु। अग्रे गच्छामः। तर्हि रूपत्रयं गार्गीपुत्राकायणिः, गार्गीपुत्रायणिः, गार्गीपुत्रिः इति रूपत्रयम्। अस्तु, अग्रिमं सूत्रं प्राचामवृद्धात् फिन् बहुलम् इति अग्रिमं सूत्रं। प्राचाम् अवृद्धात् फिन् बहुलम् इति चतुष्पदं सूत्रं। प्राचाम् अवृद्धात् फिन् बहुलम्। पुनरेकवारं प्राचाम् अवृद्धात् फिन् बहुलम् इति चतुष्पदं सूत्रम्। सूत्रार्थः अनुवृत्ति अस्ति, ततः सामान्यं तस्य आपत्यं तद्धिताः ज्ञाप्रातिपदिकादिति कॉमन अनुवृत्ति अस्ति अतिकारः। तत्र किमस्ति? फिन् प्रत्ययः विधीयते। किं कस्मात्? तत्र सूत्रार्थः स्पष्टः इति कृत्वा तस्मात् टेक्स्ट् मध्ये किमपि न दत्तं, वयं मनोरमां पश्यामः। अवृद्धसंज्ञकात् अपत्ये बहुलं फिञ्स्यादित्यर्थः। तत् वस्तुतः दुष्टं विवरणमस्ति। फिञ् प्रत्ययः तु नास्ति, फिन् प्रत्ययः अस्ति। सर्वत्र पुस्तकेषु मुद्रणदोषः अस्ति इति मन्ये। पश्यतु, अत्र फिञ् इति लिखितमस्ति, परन्तु सूत्रं तु फिन् प्रत्ययविधायकं सूत्रमस्ति, फिञ् प्रत्ययं नास्ति। अत्र मनोरमायामस्ति, पश्यतु, अवृद्धसंज्ञकादपत्ये बहुलं फिञ् स्यात्, प्राचां ग्रहणं पूजार्थम्। अस्तु, तत्र दोषः फिन् प्रत्ययः भवति, कारणं रूपमस्ति ग्लुजुकायनि इति, ग्लौजुकायनि न, ग्लुजुकायनि अस्ति, तेन कारणेन स्पष्टमस्ति फिन् अस्ति, नित्य किमपि नास्ति, तेन कारणेन आदिवृद्धिः नास्ति अत्र। तत्र तु फिन् अस्ति, तत्र कश्चन दोषः। एतद् पुरातन एडिशन् मध्ये मम हस्ते यद् टेक्स्ट् अस्ति पुरतः, तत्र तु फिन् अस्ति, परन्तु अत्र कंप्यूटर् मध्ये दृश्यते, तद् PDF मध्ये फिञ् दृश्यते। पश्यति, अतः सर्वत्र एवं समस्याः सन्ति मुद्रणे। तर्हि अवृद्धसंज्ञकात् अपत्यार्थे बहुलं विकल्पेन बहुलं किं भवति? फिन् प्रत्ययः स्यात्। सूत्रे प्राचाम् इति गृहीतमस्ति, प्राचां ग्रहणं पूजार्थं, तेषाम् आदरार्थं, प्राचीनानाम् आचार्याणां मते प्राचां ग्रहणं पूजार्थम् इति उक्तम्।
तत्र वस्तुतः प्राचां ग्रहण तत्र एक एक एतदस्ति वस्तुतः एतस्मिन् सूत्रे बहुलम् अनन्तरं प्राचां प्राचाम् इति किं विशिष्य किमपि नास्ति तर्हि अत्र वस्तुतः प्राचां ग्रहणम् अनन्तरं बहुलमिति ग्रहणस्य आवश्यकता एव नास्ति भाष्ये तु किमपि उक्तं नास्ति परन्तु वृत्तिकारः एतस्मिन् विषये चर्चितः किमर्थम् इत्युक्ते प्राचाम् इति शब्दः अस्ति बहुलम् इति शब्दः अस्ति एतद्द्वयमपि विकल्पं सूचयति विकल्पार्थं सूचयति बहुलमपि विकल्पार्थं सूचयति प्राचाम् इति शब्दः अपि विकल्पार्थमेव सूचयति खलु प्राचीनानाम् आचार्याणां मते एवमस्ति इदानीम् एवमस्ति मन्मते एवमस्ति इति तद् वस्तुतः एकदृष्ट्या प्राचाम् इत्यपि विकल्पार्थकप्रयोगः तर्हि तस्य द्वयोः आवश्यकता का अस्ति विकल्पविधि करणीया चेत् आचार्यः विकल्पविधि इति यदि आवश्यकमस्ति तर्हि किमर्थं तद् एवं करणीयम् अर्थात् तद् पूर्वतनसूत्रात् अन्यतरस्याम् इति अनुवृत्तिं कृत्वा कर्तुं शक्यते पुत्रान्तात् अन्यतरस्याम् इति सूत्रमस्ति 159 एतद् 160 अनन्तरसूत्रमस्ति विकल्पं कर्तुम् इच्छति विकल्पविधिः अस्ति तर्हि आचार्यः साक्षात् अन्यतरस्याम् इति अनुवृत्तिं कृत्वा तत् कार्यं सम्पादयितुं शक्नोति तदर्थं पुनः किमर्थं बहुलग्रहणम् तर्हि तत्र किमस्ति तेन किं ज्ञातव्यमस्ति बहुलग्रहणं तु प्राचां ग्रहणं तु विकल्पं दर्शयितुं नास्ति प्राचां ग्रहणं तु तेन कारणेन वयं वदामः प्राचीनानाम् आचार्याणां सम्मानार्थकं तत्र स्थापितवान् इति तदेव पूजार्थम् इति उक्तं तत्र उक्तं खलु प्राचां ग्रहणं पूजार्थम् इति उक्तं तत्र तस्य स एव अर्थः तत्र किमस्ति बहुलग्रहणेन किमस्ति बहुलग्रहणं तु क्वचित् प्रवृत्ति क्वचित् अप्रवृत्ति इति अस्ति बहुलग्रहणं तु तथा एवं वैकल्पिकं भवितव्यम् इति नास्ति कुत्रचित् भवति कुत्रचित् न भवति इति अस्ति बहुलग्रहणम् एतद्द्वयमपि स्वीकृत्य वयं पश्यामः चेत् तत्र तु ग्लुचुकायनि इति एकमेव रूपमस्ति अपरं रूपं नास्ति इति तस्य आशयः अर्थात् प्राचा बहुलग्रहणस्य चिन्ता नास्ति बहुलग्रहणे तु क्वचित् तत्र सर्वत्र बहुलग्रहणं ददाति चेत् सर्वत्र रूपद्वयं भवेत् इति नास्ति बहुलग्रहणस्य चतुर्विधं बाहुलकं वदन्ति इति अस्ति चतुर्विधं बाहुलकं वदन्ति अर्थात् क्वचित् प्रवृत्ति क्वचित् अप्रवृत्ति क्वचित् विभाषा क्वचित् अन्यदेव इति अस्ति तर्हि तेन कारणेन तत्र भवितव्यम् इति नास्ति क्वचित् प्रवृत्तिः भवति क्वचित् अप्रवृत्तिः भवति सो प्रवृत्तिः भवति चेत् ग्लुचुकायनि इति रूपं भवति प्रत्ययस्य अस्य प्रवृत्तिः भवति अत्र ग्लुचुकायनि इति रूपं विषयः प्राचाम् इत्यस्य अस्ति तर्हि प्राचाम् इत्यस्य सम्मानपूर्वकप्रयोगः इति उक्तं तेन एतद्द्वयम् इदानीं नास्ति तेन तत्र पश्यतु ग्लुचुकायनि इति रूपं भवति ग्लुचुकायनि इति रूपं भवति तर्हि ग्लुचुकस्य अपत्यं पुमान् ग्लुचुकस्य अपत्यं पुमान् ग्लुचुक शब्दात् भिन्न प्रत्ययः ग्लुचुक शब्दात् फिन् प्रत्ययः आयन आदेशः इ आयनि फिन् भवति चेदपि आयनि इत्येव भवति तर्हि ग्लुचुक आयनि यस्य इति अकारलोपः ग्लुचुक आयनि ग्लुचुकायनि इति रूपं भवति ग्लुचुकायनि यदि भवन्तः चिन्तयति बहुलग्रहणस्य वयं विकल्पार्थमेव स्वीकुर्मः इति अस्ति चेत् बलेन मया करणीयमेव अस्ति इति करोति चेत्
ग्लौचुकिः इति रूपं स्वीकरोतु तावदेव। किं रूपं भवति? ग्लौचुकी। न न बहुलग्रहणमस्ति। अहं क्वचित् विभाषा इति पक्षमेव अत्र स्वीकरोमि इति अस्ति कस्यचित् मनसि। तर्हि अत इञ् इति सूत्रेण किं भवति? ग्लौचुकिः इति रूपं भवति। अत इञ् इति अस्ति एव, कामन् अस्ति। अत इञ् अस्ति अकारान्तशब्दः, ग्लुचुकशब्दः, अत इञ् भवति। न एतद्विना मम निद्रा न भवति, मम रूपम् आवश्यकं तत्र चेत् ग्लौचुकिः इति रूपं भवति। अस्ति एव अस्ति। तर्हि तत्र पश्यतु, तेन कारणं किमस्ति? दाक्षी इति शब्दः अस्ति। दक्षशब्दः, दक्षस्य अपत्यमस्ति। तत्र पश्यतु, तत्र न भवति। तत्र फिञ् प्रत्ययः फिन् प्रत्ययः न भवति तत्र। तदेव क्वचित् प्रवृत्ति क्वचित् अप्रवृत्ति इत्यस्य। तत्र तु न भवति। दाक्षी इत्यत्र तथा रूपं न भवति। दाक्षायिणी इति रूपं नास्ति। भिन्नार्थे अस्ति दाक्षायिणी, अस्मिन् अर्थे नास्ति। अग्रे तावदेव अस्ति खलु। प्राचामवृद्धात् भिन् बहुलम्। मनोरमाकारः अवृद्धात् किम् इत्यस्य दलप्रयोजनं प्रतिपादयति। अवृद्धात् किम् इति तत्र उदाहरणं राजदन्तिः इति उदाहरणम् उक्तं। राजदन्तिः तत्र वृद्धसंज्ञकवर्णः अस्ति। राजदन्तस्य अपत्यं राजदन्तिः। राजदन्तः इति कश्चन कस्यचित् नाम स्यात्। राजदन्तः इति दन्तेषु अपि राजदन्तः अस्ति, तद्भिन्नम्। राजदन्तः इति तत्र समासप्रकरणे एकं सूत्रमस्ति खलु। राजदन्तादिषु राजदन्तादिषु परं तद्भिन्नम्। अत्र राजदन्तः इति सः दन्तः नास्ति। राजदन्तः इति पुरतः बृहद्दन्ताः भवन्ति, ते राजदन्ताः। दन्तानां राजा, तर्हि राजदन्तः इति। दन्तानां राजा राजदन्तः इति। अस्तु, राजदन्तस्य अपत्यं राजदन्ति। तत्र तु पश्यतु, फिन् प्रत्ययः न भवति। तदेव बहुलग्रहणस्य आशयः। क्वचित् प्रवृत्ति क्वचित् अप्रवृत्ति इति। तदेव न क्षम्यतां, तद् अवृद्धात् किम् इत्यस्य बहुलग्रहणात् नैह दाक्षी। तद् दाक्षी इति बहुलग्रहणस्य प्रत्युदाहरणम् इति तत्र विषयः। तावदेव अस्ति। अग्रे गच्छामः। मनोर्जातावन्यतौ शुक् च इति सूत्रम्। सूत्रमेव किञ्चित् विशिष्टमस्ति। मनोर्जातावन्यतौ शुक् च। शुक् आगमः, शुक् आगमः विधीयते अनेन सूत्रेण। मनोः जाता, मनोः पदच्छेदः कथं भवति? मनोः जातौ अन्यतौ शुक् च। मनोः जातौ तत्र किमस्ति? मनुशब्दाद् अन्य यत् एतौ प्रत्ययौ स्तः तयोः परयोः मनुशब्दस्य शुकागमश्च प्रकृतिप्रत्ययसमुदायेन जातौ गम्यायाम् इत्यर्थः इति। किञ्चित् दीर्घं विवरणमस्ति, पश्यतु। मनुशब्दात् एतत् कुत्र अस्ति? मनोरमायां पश्यतु। मनुशब्दात् अन्य यत् एतौ प्रत्ययौ स्तः पुनः तयोः शुकागमश्च इत्यर्थः। मनुशब्द अनन्तरं प्रकृतिप्रत्ययसमुदायेन जातौ गम्यायाम् इत्यर्थः। अर्थात् प्रकृतिप्रत्ययौ मिलित्वा कस्मिन् अर्थे? जातौ इति।
जात्यर्थे जाति विशिष्टार्थे मनुशब्दात् जाति विशिष्टार्थे मनुशब्दात् एतौ द्वौ प्रत्ययौ गौ अन्य प्रत्ययः अपि भवितुमर्हति यत् प्रत्ययः अपि भवितुमर्हति द्वयोरपि किं भवति तत्र उक्तं शुक्कागमः अपि भवति शुक्कागमः इति ष भवति ककारस्य संज्ञालोपः भवति उकारस्य अपि संज्ञालोपः तर्हि कथं भवति इति पश्यामः समुदायार्थे अस्ति समुदाय तर्हि तत्र पश्यतु मनुष्यनामानि सन्ति निघण्टु मध्ये मनुष्यनामानि 25 नामानि सन्ति मत्वा पश्यदेव मत्वा कर्माणि सीव्यन्ति इति मनुष्यः मनस्यमानेन सृष्टाः इति मनुष्यः मनस्यतिः पुनर्मनस्वी भावे इति मनुष्यः मनोः अपत्यं मनुषो वा इति निरुक्ते एतस्मिन् विषये बहु विवरणानि सन्ति अस्तु तर्हि तत्र तदेव मनोरमायां पश्यतु न अत्र अपत्यग्रहणं सम्बध्यत इति भावः अत्र अपत्यग्रहणं न सम्बध्यते अर्थात केवलम् अपत्यम् इत्यर्थे नास्ति एतत् अन्यथा मानुषा इत्यत्र यञ्जोश्च इति लुक् स्यात् इति बोध्यम् अगर यदि वयम् अपत्यग्रहणम् अत्र स्वीकुर्मः तर्हि मानुषा इत्यत्र यञ्जोश्च इति लुक् भवति इति भवति लुक् लोपः भवति तर्हि अपत्यार्थः अत्र नास्ति इति एतस्य सारांशः तर्हि कथं भवति तत्र मनुष्यस्य मानुषः मानवसमुदायः इत्यर्थः मानवसमुदायः इत्यर्थे मनोः अपत्यं जातिः मनु अन्यप्रत्ययः मनु अन्यप्रत्ययः शुक्कागमः ष इति अवशिष्यते मनु ष अ मनु ष अ अन्यस्ति ञित् अस्ति आदिवृद्धि मानुष अ मानुष मानुषः आदिवृद्धि मानुषः सुप्रत्ययरुत्वे विसर्गे मानुषः इति रूपं भवति मनोः अपत्यं जाति समुदायः इत्यर्थे मानुषः इति रूपं मानुषः अपरं रूपं यत् प्रत्ययः भवति चेत् तत् कथं भवति यत् प्रत्ययः भवति चेत् मनु य शुक्कागमः मनु ष य मनुष्य तत्र आदिवृद्धिः न भवति